श्री गुरुभ्यो नमः। हरे नमः। अथ श्रीमन्नारायणीयम् अथ षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः तद्भक्तात्मा चन्दनाद्रौ कदाचित् तत्सेवायामग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्। कुम्भोद्भूतिसम्भृत क्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति। शप् शप्त्वाथैनं प्रत्यगात् सोऽपि लेभे अस्तीन्द्रत्वं तत्स्मृतिव्यक्तिधन्यम्। दुग्धाम्बोधेर्मध्यभाजि त्रिकूटे क्रीडन् शैले यूथपोऽयं वशाभिः सद्वान् जन्तुरत्यवर्तिष्ठशक्त्या तद्भक्तानां कुत्र नोत्कर्षलाभः। स्वेन स्थेम्ना दिव्यदेशक्तशक्त्या सोऽयं खेदान्न प्रजानन् कदाचित्। शैलप्रान्ते घर्मतान्तः सरस्यां यूतैः साधन् तत्प्रणुन्नोभिरेमे। ओहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः। जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि शान्तिदोषि स्वकानां। तत्सेवाया वैभवात् दुर्निरोधं युध्यन्तं तं वत्सराणां सहस्रं। प्राप्ते काले तत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यधास्त्वम्। आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डो क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन् निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादित्परात्मन्। श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्राह्मेशाद्येनाहमित्यप्रयाते। सर्वात्मा त्वं भूरि कारुण्यवेगात् ताक्ष्यारूढः प्रेक्षितो भूः पुरस्तात्। हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रवर्यं व्यदारीः। गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्य देदीप्यते स्म। एतद्वृत्तं त्वाञ्च माञ्च प्रगेयः गो यत् सोऽयं भूयसे श्रेयसे स्यात्। युक्तत्वैनं तेन साधं गतस्त्वं धृष्ण्यो विष्णो पाहि वातालयेश। ओमिति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तविंशतितमं दशकं क्षीराब्धिमथनं कूर्मावतारवर्णनं च। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमुदिते शशापशाकं शक्रं काक्षान्तिस्तदितरदेवतांश जनानां देवतांश जानां शापेन प्रथितजरेथ निर्जरेन्द्रे देवेष्टप्यसुरजितेषु निष्प्रभेषु। शर्वाग्यः कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः। ब्रह्मादे स्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना। हे देवादिति च कुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम्। सन्धानं कृतवती दानवैः सुरौघे मन्थानं नयति मदेन मन्दराद्रिं। भृष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ। आधाय द्रुतमथ वासिकीं वरत्रां पाथोधौ विनिहित सर्वबीजजाले। प्रारब्धे मथन विधौ सुरासुरैस्तैः व्याजात् व्याजात्वं भुजगमुखे करोत्सुरारीन्। क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने। देवेषु व्यथिततमेषु तत्प्रियैषीः प्राणैषिः कमठतनुं कठोरपृष्ठाम्।
वज्रास्ति स्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधे अम्भोधेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सत्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्रन्यस्तैकस्थिरतर हस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्ता नुनुवुरुपात पुष्पवशाः दैत्योघे भुजगमुखानिलेन तप्ते तेनैव कुलेऽपि किञ्चिदार्ते कारुण्यत्तव किल देव वारिवाहाः प्रावशन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्र तत्राधौ चिरमथितेऽपि निर्विकारे एकस्त्वङ्करयुगकृष्टसत्पराजः सम्राजन् पवनपुरेश पाहि रोगात्। ओमिति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ अष्टाविंशतितमं दशकम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च गरलन्तरालं पुरस्तात् जलेधेरुद्विजकालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमतत्सु सुरासुरेषु जाता सुरभिस्तां ऋषि शून्यधास्त्रिधामन् हयरत्न बभू तथेभरत्नं चाप्सरसस्सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदये तदैव दिव्यै तरसेन्द्रो मणिपीठिकां व्यतारेत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेक जलानुपातिमुग्ध त्वद्पाङ्गैरवमुषिताङ्गवल्लीं मणिकुण्डलपीत चेलहार प्रमुखैस्ताम् अमरा दयोन्वभूषन् वरुणस्रजमात भृङ्गनादां दधति सा कुचकुम्भमन्दयाना पदशिञ्जित नूपुरा त्वां कलितव्रीलविलासमाससाद गिरीशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये विहिता त्वययानयापि दिव्यमाला वरसा तरसा ममान्निथैनां भुवनानां जननीमनन्यभावां तदुरो विलसत्तदीक्षिण श्रीः परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहन विभ्रमा तदानीं पदयन्ति खलु वारुणी निरागात् तमसः पदवी मदास्त्वमेनाम् सम्माननया महासुरेभ्यः कारुण्याम्बुद सुन्दरस्तदा त्वं ननु धन्वन्तरि रुथितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हरमारुतालयेश। ओमिति श्रीमन्नारायणीये अमृतमथने कालकूटाद्युत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्ति वर्णनं चेति अष्टाविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ एकोनत्रिंशत्तमं दशकं देवानाम्
स्वलब्धि प्रकारवर्णनम्। उद्गच्छतस्तव कराद् अमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधितदेव भवत्प्रभावात् उद्यत् स्वयूत्य कलहादिति च बभूवुः। श्यामामृचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डल भङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलः प्रतियुत्स्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामिति आरूढरागविवशानभियाचतो मून् विश्वस्यते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधा कलशमेषु तदत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाण पङ्क्तिप्रभेद विनिवेशित देवदैत्याः लीला विलासगतिभिः समदा सुधान्ताम् अस्मास्त्रियं प्रणयिनी यसुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्ध परिपीत सुधुं व्यलावीः वृत्तसुधाहरणयोग्य फलं परेषु तत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽथ मूर्च्छति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः कङ्कालने मथमालि मुखान् जगन्थ शक्रो जघान बलिजम्भ बलान् सपाकान् शुष्कार्द्रदुष्करवधे नमुचौ चलूने फेनेन नारदगिरान्यरुणोरुणन्तं स्वम् योषा वपुर्दनुजमोहनमाहितन्ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूते समं गिरिजया च गतः पदन्ते श्रुत्वा ब्रवीद् अभिमतं त्वमथौ तिरोधाः आरामसीमनि च कन्दुक घातशीला लोलायमाननयनाङ्कमनिं मनोज्ञां त्वामेष वीक्ष्य विकलद्वसनां मनोभू वेगाद्दनङ्ग रिपुराङ्ग समालिलिङ्ग भूयोऽपि विद्रुतवतीमुपधाव्य देवः वीर्यप्रमोक्ष विकसत्परमार्थबोधः सन्मानितस्तव महत्तमुवाच देव्यै तत्तादृशस्त्वमवात निकेतनाथ। ओमिति श्रीमन्नारायणीये देवानाम् अमृतोपलब्धि प्रकार वर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ 30तमं दशकं वामनावतार वर्णनम्। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुक्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीन सुरान् त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः पुत्रातिदर्शनवशाददितिर्वृषण्ण तङ्काश्यपन् निजपतिं शरणं प्रपन्न तत्पूजनं तदुदितं हि पयोव्रताख्यम् सा द्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावधो त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमुदिते प्रणुतो विधात्रा प्रासूत च प्रकट वैष्णव दिव्य रूपं सा द्वादशी श्रवण पुण्यदिने भवन्तं पुण्याश्रमं तमभिवर्षति पुष्पवर्षैः अशाकुले सुरकुले कृततूर्य घोषे भद्वाञ्जलिं जय जयेति नतः पृथिव्यां तन्तक्षणेव पटुतमौ वटुरूपमाधाः
तावत् प्रजापतिमुखैरुपनीयमौञ्जी दण्डाजिनाक्ष वलयादिभिरर्च्यमानः देदीप्यमानवपुरीशकृताग्निकार्यः तं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचित गौरवं प्राक् व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मति रणार्थमिवादधानः दण्डं च दानवदनेष्विव सन्निधातुं तान्नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वयि रुचा तव रुद्धनेत्रैः भास्वान् किनेशदहनो नु सनत्कुमारः योगी नु कोऽयमिति शक्रमुखे शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिपूज्य पादौ तत्तोयमन्नधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया कृतभिर्द्विजेषु विश्वसतो नु तदिदन्तितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्त्वं विभो गुरुपुरालय पालयेथाः। ओमिति श्रीमन्नारायणे वामनावतारवर्णनं नाम 30तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अत 31तमं दशकं बलिदर्पहरणवर्णनम्। प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि पामाराध्यन्नजित रचयन्नञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितो विप्रसूनो वद त्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्यकारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहेतु निगदिते कस्य हास्यन्यवा स्यात् विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुने त्यालपत्वां सदृप्यन् यस्माद्दर्पात् त्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धं चासा भगमदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितः भृष्टपैर्नापि तुष्येत् युत्युक्तेऽस्मिन् वरद भवते धातुकामेऽथतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थम् मामादेयं हरिरयमिति व्यक्तमेवापभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशक्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोय पूर्वं निस्सन्देहं धृतिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मूचुर्षयः सामराः पुष्पवर्षं दिव्यरूपं तव च ददिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृदधत् अवधीकृत्य विश्वाण्डभाण्डं तत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसि च दपुनाद्य जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुनृते खेचरैरुत्सवेऽस्मिन् भूरिन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिर्मृते भर्तुरारब्धयुधाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः कार्तीः कन्दिश मम पदं किन्न विश्वेश्वरोऽसि
पादं मूर्धि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्त्वं स्वयमुपगतो मानयन्नस्तवीत्वान् नर्पोचित्ये विहितमखिलं दैत्य सिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्तं च पश्चात् मत्सायुज्यं भज च पुनरेति अन्वगृह्णा बलिं तं विप्रे सन्तानितमखवरः पाहि वातालयेश। ओमिति श्रीमन्नारायणे बलिदर्पहरणवर्णनं नाम एकत्रिंशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ द्वात्रिंशत्तमं दशकं मत्स्य अवतारवर्णनम्। पुरा हयग्रीव महासुरेण षष्टान्तरौत्यद काण्डकल्पे निद्रोन्मुख ब्रह्म मुखाद्धृतेषु धृतेषु वेदेष्वधितः स किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीम् कराञ्जलौ सञ्ज्वलिता कृतिस्त्वम् अदृश्यतः कश्चन बालमीनः क्षिप्तञ्जले त्वां चकितं विलोक्य निन्येऽम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशिञ्च कूपं वापिं सरश्चानशिषे विभो त्वं योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते प्राप्ते त्वदुक्ते वारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिण्युद्गूर्णमानः शरणं ययौ त्वाम् धारान्तदादेश करीमवाप्तां नौ रूपिणी मारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविर्भूर्महीयान् झषाकृतिं योजनलक्षदीर्घां दधानमुच्चैस्तर तेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या तत्तुङ्ग शृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारेः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यम् अनुमादधानः क्रोधादयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन् निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागार पते प्रपायाः। ओमिति श्रीमन्नारायणीय मत्स्यावतार वर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। ओम श्री हरे नमः।